प्रत्यभिज्ञायते
स्वप्ने जागृति एष पुरुषो माया परिणामितः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये पूरं मांस्यनरोदिरो परमः नाथो हिमांशु पुमान् विद्याभाति चराचरात्मकमिदं यस्यैव मूर्ध्यष्टकम् नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभोः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणार्थदर्थमननात् ज्ञानाच्च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत् पुनरष्टधा परिणतं च ऐश्वर्यमव्याहतम् सिद्ध्येतत् पुनरष्टधा परिणतं च ऐश्वर्यमव्याहतम्. 46, page 46, Guru Ashtakam. शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरं विपत्ने ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्व
रम्य